चतुःपञ्चाशः सर्गः लङ्कादाहः। वीक्षमाणस्ततो लङ्काम् कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। किं नु खल्ववशिष्ठम् मे कर्तव्यमिह साम्प्रतम् यदेषाम् रक्षसाम् भूयः सन्तापजननम् भवेत्। वनम् तावत् प्रमथितम् प्रकृष्टा राक्षसा हताः बलैकदेशक्षपितः शेषम् दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्ययम् मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणम् न्याय्यम् कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहाद्गृहम् राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसंत्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निम् तत्र स निक्षिप्य श्वसनेन समो बली। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निम् कालानलशिखोपमम्। वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूथपः जम्बुमाले सुमालेश्च ददाह भवनम्। ततः रश्मिकेतोश्च भवनम् सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनम् मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनम् ब्रह्मशत्रोस्तथैव च नरान्तकस्य कुम्भस्य नुकुम्भस्य दुरात्मनः वर्जयित्वा महातेजा विभीषणगृहम् प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेषु वृद्धिमताम् वृद्धिम् ददाह स महाकपिः। सर्वेषाम् समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसंकाशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम्। ननाद हनुमान् वीरो युगान्ते जलदो यथा श्वसनेन च संयोगात् अतिवेगो महाबलः कालाग्निरिव सन्दीप्तः प्रावर्धत हुताशनः। प्रवृद्धमग्निम् पवनः तेषु वेश्म स्वचारयत् अभूच्छ्वसनसंयोगात् अतिवेगो हुताशनः। तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्धरणीतले भवनानीव सिद्धानाम् अम्बरात् पुण्यसंक्षये। सञ्जज्ञे तुमुलः शब्दो राक्षसानाम् प्रधावताम् स्वगृहस्य परित्राणे भग्नोत्साहोर्जितश्रियाम्। नूनमेषोऽग्निरायातः कपिरूपेण हा इति क्रन्दन्त्यः सहसापेतुः स्तनन्धयधरा स्त्रियः। काश्चिदग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामिन्य इवाम्बरात् वज्रविद्रुमवैदूर्यमुक्ता रजतसंहितान्
विचित्रान् भवनाद्धातून् स्यन्दमानान् ददर्श सः नाग्निस्तृप्यति काष्ठानाम् तृणानाम् च यथा तथा हनुमान् राक्षसेन्द्रेणाम् वधे किञ्चिन्न तृप्यति नाग्नेर्नापि विशस्तानाम् राक्षसानाम् वसुन्धरा न हनुमद्विशस्तानाम् राक्षसानाम् वसुन्धरा क्वचित् किंशुकसंकाशाः क्वचित् शाल्मलिसन्निभाः क्वचित् कुङ्कुमसंकाशाः शिखावह्नेश्च काशिरे हनुमता वेगवता वानरेण महात्मना लङ्कापुरम् प्रदग्धम् तत् रुद्रेण त्रिपुरम् यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयम् प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधेदि विस्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षशरीराज्य समर्पितार्चिः आदित्यकोटिसदृशः सुतेजा लङ्काम् समस्ताम् परिवार्य तिष्ठन् शब्दैरनेकैरशिनिप्रगूढैः भिन्दन्निवाण्डम् प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रूक्षप्रभः किंशुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभा प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणोऽनिलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयम् स्वयमेव कालः किम् ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किम् वैष्णवम् वा कपिरूपमेत्य रक्षो विनाशाय परम् सुतेजः अनन्तमव्यक्तमचिन्त्यमेकम् स्वमायया साम्प्रतमागतम् वा इत्येव भूचुर्रो बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घाम् सगृहाम् सवृक्षाम् दग्धाम् पुरीम् ताम् सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा शाश्वरथा स नागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलम् शशब्दम् हा तात हा पुत्रक कान्तमित्र हा जीवितम् भोगयुतम् सुपुण्यम् रक्षोभिरेवम् बहुधा ब्रुवद्भिः शब्दकृतो घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूता बभूव शापोपहतेन लङ्का ससम्भ्रमत्रस्त विषण्णराक्षसाम् समुज्ज्वलज्वालहुताशनाङ्किताम् ददर्श लङ्काम् हनुमान् महामनाः स्वयम्भुकोपापहताभिवावनिम् भङ्क्त्वा वनम् पादपरत्नसङ्कुलम् हत्वा च रक्षांसि महान्ति संयुगे दग्धा पुरीम् ताम् गृहरत्नमालिनीम् तस्थौ हनुमान् पवनात्मजः कपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवांशुमाली स राक्षसांस्तान् सुबहुंश्च हत्वा वनम् च भङ्क्त्वा बहुपादपम् तत् विसृज्य रक्षो भवनेषु चाग्निम् जगाम रामम् मनसा महात्मा ततस्तु तम् वानरवीरमुख्यम् महाबलम् मारुततुल्यवेगम् महामतिम् वायुसुतम् वरिष्ठम् प्रतुष्टुवर्देव गणाश्च सर्वे भङ्क्त्वा वनम् महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीम् रम्याम् रराजस महाकपिः तत्र देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः
दृष्ट्वा लङ्काम् प्रदग्धाम् ताम् विस्मयम् परमम् गताः तम् दृष्ट्वा वानरश्रेष्ठम् हनुमन्तम् महाकपिम् कालाग्निरिति संचिन्त्य सर्वभूतानि तत्रसुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधर किन्नराश्च भूतानि सर्वाणि महान्ति तत्र जग्मुपराम् प्रीतिम् अतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24 सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे लङ्कादाहो नाम 54 सर्गः।